ओं नमो भगवते वासुदेवाय। श्रीशुक उवाच। एकदा तु सभामध्ये आस्थितो मुनिभिर्वृतः ब्राह्मणैः क्षत्रियैर्वैश्यैर्भ्रातृभिश्च युधिष्ठिरः आचार्यैः कुलवृद्धैश्च ज्ञातिसम्बन्धिबान्धवैः शृण्वतामेव चैतेषामाभाष्येदमुवाचः। युधिष्ठिर उवाच। क्रतुराजेन गोविन्दराजसूयेन पावनीः यक्ष्ये विभूतिर्भवतस्तत्सम्पादयनः प्रभो। त्वत्पादुके अविरतं पर्येचरन्ति ध्यायन्त्यभद्रनशनेषु च यो गृह्णन्ति विन्दन्ति ते कमलनाभभवापवर्गमाशासते यदित आशिष ईशनान्ये तद्देव देव भवतश्चरणारविन्दसेवानुभावमिह पश्यतु लोक एषः। ये त्वां भजन्ति न भजन्त्युत वो भयेषां निष्ठां प्रदर्शय विभो कुरु सृञ्जयानाम्। न ब्रह्मणः स्वपरभेदमतिस्तव स्यात् सर्वात्मनः समदृशस्व सुखानुभूतेः। संसेवतां सुरतरोरिव ते प्रसादः सेवानुरूपमुदयो न विपर्ययोऽत्र। श्रीभगवानुवाच। सम्यग्व्यवसितं राजन् भवता शत्रुकर्षण कल्याणी येन ते कीर्तिर्लोकाननुभविष्यति। ऋषीणां पितृदेवानां सुहृदामपि नः प्रभो सर्वेषामपि भूतानामीप्सितः क्रतुराडयम्। विजित्य नृपतीन् सर्वान् कृत्वा च जगतीं वशे संभृत्य सर्वसंभारानाहरस्व महाक्रतुम्। एते ते भ्रातरो राजन् लोकपालांश सम्भवाः जितोऽस्म्यात्मवता तेऽहं दुर्जयो यो कृतात्मभिः। न कश्चिन्मत्परं लोके तेजसा यशसा श्रिया विभूतिभिर्वाभिभवेद्देवोऽपि किमु पार्थिवः। श्रीशुक उवाच। निशम्य भगवद्गीतं प्रीतः फुल्लमुखाम्बुजः भ्रातॄन् दिग्विजये युङ्क्तविष्णुतेजोपबृंहितान्। सह देवं दक्षिणस्यामादिशः सह सृञ्जयैः दिशि प्रतीच्यान्नकुलमुदीच्यां सव्यसाचिनम्। प्राच्यां वृकोदरं मत्स्यैः केकयैः सह मद्रकैः ते विजित्य नृपान् वीरा आजह्रुर्दिग्भ्य ओजसा। अजातशत्रवे भूरि द्रविणं नृपयक्ष्यते श्रुत्वा जितं जरासन्धं नृपतेर्ध्यायतो हरिः। आहोपायन्तमेवाद्य उद्धवोऽयमुवाचः। भीमसेनोऽर्जुनः कृष्णो ब्रह्मलिङ्गधरास्त्रयः जग्मुर्गिरिव्रजन्तात बृहद्रथसुतो यतः। ते गत्वातिथ्यवेलायां गृहेषु गृहमेधिनम् ब्रह्मण्यं समयाचेरन् राजन्या ब्रह्मलिङ्गिनः। राजन् विद्यतिथीन् प्राप्तानर्थिनो दूरमागतान् तन्नः प्रयच्छ भद्रन्ते यद्वयं कामयामहे। किं दुर्मर्षन्ति तिक्षूणां किमकार्यमसाधुभिः किं न देयं वदान्यानां कः परः समदर्शिनां। यो नित्येन शरीरेण सताङ्गेयं यशो ध्रुवम् नाचिनोति स्वयं कल्पः स वाच्यशोच्य एव सः। हरिश्चन्द्रो रन्ति देववुञ्छवृत्तिः शिबिर्बलिः व्याधः कपोतो बहवो ह्यध्रुवेण ध्रुवं गताः। श्रीशुक उवाच। स्वरैराकृतिभिस्तांस्तु प्रकोष्ठैर्जाहतैरपि राजन्यबन्धून् विज्ञाय दृष्टपूर्वा न चिन्तयत्। राजन्यबन्धवो ह्येते ब्रह्मलिङ्गानि बिभ्रति ददामि भिक्षितं तेभ्य आत्मानमपि दुस्त्यजम्।
बलेर्नुश्रूयते कीर्तिर्वितता दिक्ष्वकल्मषा ऐश्वर्याद्भ्रंशितस्यापि विप्रव्याजेन विष्णुना श्रियञ्जिहीर्षतेन्द्रस्य विष्णवे द्विजरूपिणे जानन्नपि महीं प्रादाद्वार्यमाणोऽपि दैत्यराट् जीवता ब्राह्मणार्थाय कोऽन्वर्थः क्षत्रबन्धुना देहेन पतमानेन नेहता विपुलं यशः इत्युदारमतिः प्राह कृष्णार्जुनवृकोदरान् हे विप्राव्रियतां कामो ददाम्यात्मशिरोऽपि वः श्रीभगवानुवाच युद्धं नो देहि राजेन्द्रद्वन्द्वशो यदि मन्यसे युद्धार्थिनो वयं प्राप्ता राजन्यानान्नकाङ्क्षिणः असौ वृकोदरः पार्थस्तस्य भ्रातार्जुनो ह्ययम् अनयोर्मातुलेयं मां कृष्णं जानीहि ते रिपुम् एवमावेदितो राजा जहासोच्चैस्ममागधः आह चामर्षितो मन्दा युद्धं तर्हि ददामि वः न त्वया भीरुणा योत्स्ये युधि विक्लवचेतसा मथुरां स्वपुरीं त्यक्त्वा समुद्रं शरणं गतः अयं तु वयसा तुल्यो नातिसत्त्वो न मे समः अर्जुनो न भवेद्योद्धा भीमस्तुल्यबलो मम इत्युक्त्वा भीमसेनाय प्रादाय महतीं गदां द्वितीयां स्वयमादाय निर्जगाम पुराद्बहिः ततः समेखले वीरौ संयुक्ता वितरेतरौ जघ्नदुर्वज्रकल्पाभ्यां गदाभ्यां रणदुर्मदौ मण्डलानि विचित्राणि सव्यं दक्षिणमेव च चरतोः शुशुभे युद्धं नटयोरिव रङ्गिणोः ततश्चटचटा शब्दो वज्रनिष्पेषसन्निभः गदयोः क्षिप्तयो राजन् दन्तयोरिव दन्तिनोः ते वै गदे भुजजवेन निपात्यमाने अन्योन्यतोंसकटिपादकरोरुजत्रून् चूर्णी बभूवतु रुपेत्य यथार्कशाखे संयुध्यतोर्द्विरदयोरिव दीप्तमन्व्योः इत्थन्तयोः प्रहतयोर्गदयोर्नृवीरौ क्रुद्धौ स्वमुष्टिभिरजस्पर्शैरपिष्टाम् शब्दस्तयोः प्रहरतोरिभयोरिवासीन्निर्घातवज्रपरुषस्तलताडनोत्थः तयोरेवं प्रहरतोः समशिक्षाबलौजसोः निर्विशेषमभूद्युद्धमक्षीणजवयोर्नृप एवं तयोर्महाराजयुध्यतोः 27 दिनानि निरगंस्तत्र सुहृद्वन्निशितिष्ठतोः एकदा मातुलेयं वै प्राह राजन् वृकोदरः न शक्तोऽहं जरासन्धं निर्जेतुं युधि माधव शत्रोर्जन्ममृते विद्वान् जीवितं च जराकृतं पार्थमाप्यायजन् स्वेन तेजसा चिन्तयद्धरिः सञ्चिन्त्यारिवधोपायं भीमस्यामोघदर्शनः दर्शयामास विटपं पाटयन्दिव संज्ञया तद्विज्ञाय महासत्त्वो भीमः प्रहरतां वरः गृहीत्वा पादयोः शत्रुं पातयामास भूतले एकं पादं पदाक्रम्य दोर्भ्यामन्यं प्रगृह्य सः गुदतः पाटयामास शाखामिव महागजः एकपादोरुवृषणकटिपृष्ठस्तनां सखे एकबाह्वक्षिभ्रूकर्णे सकले ददृशुः प्रजाः हाहाकारो महानासीन्निहते मगधेश्वरे पूजयामास तुर्भीमं परिरभ्य जयाच्युतौ सह देवं तत्तनयं भगवान् भूतभावनः अभ्यषिञ्चदमेयात्मा मगधानां पतिं प्रभुः मोचयामास राजन्यान् समृद्धा मागधेन ये इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां
दशमस्कन्धे उत्तरार्धे जरासन्धवधो नाम 2सप्ततितमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।